आरोगो भ्राजः पडरः पतङ्गः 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 स्वर्णरो ज्योतिषीमान् विभासः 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 ते अस्मै सर्वे दिवमातपन्ति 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 ऊर्जम् दुहाना अनपस्फुरन्त इति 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 कश्यपोष्टमः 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 समहामीर्न जहाति समहामीर्न जहाति समहामीर्न जहाति समहामीर्न जहाति समहामीर्न जहाति तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति यत्ते शिल्पं कस्य परोचनावतु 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 इन्द्रियावत् पुष्कलं चित्रभानु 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 यस्मिन् सूर्या अर्पिता सप्तसाकं यस्मिन् सूर्या अर्पिता सप्तसाकं यस्मिन् सूर्या अर्पिता सप्तसाकं यस्मिन् सूर्या अर्पिता सप्तसाकं यस्मिन् सूर्या अर्पिता सप्तसाकं